नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं ब्रह्माण्डमहापुराणस्य विषये आलोचनां कुर्मः। सर्वे भवन्तः जानन्ति यत् इदं ब्रह्माण्डमहापुराणं व्यासदेवः अरचयत्। मत्स्यपुराणानुसारं ब्रह्माण्डमहापुराणं ब्रह्मा उवाच। ब्रह्माण्डमहापुराणं ब्रह्मा भविष्यकल्पे अवदत्। मत्स्यमहापुराणानुसारं ब्रह्माण्डमहापुराणे 200-12सहस्रम् इत्युक्ते 12,200 श्लोकाः सन्ति। नारदीयमहापुराणानुसारं ब्रह्माण्डमहापुराणे 12,000 नाम 12,000 श्लोकाः सन्ति। ब्रह्माण्डमहापुराणे 12,000 श्लोकाः सन्ति इति श्रीमद्भागवत ब्रह्मवैवर्त पुराणे 2 च अङ्गीकुरुतः। ब्रह्माण्डमहापुराणे 4 पादाः सन्ति। ब्रह्माण्डमहापुराणस्य प्रथमपादस्य नाम प्रक्रियापादः भवति। ब्रह्माण्डमहापुराणस्य द्वितीयपादस्य नाम अनुसंगपादः भवति। ब्रह्माण्डमहापुराणस्य प्रक्रियानुसंगपादौ पूर्वभागनाम्ना एव प्रसिद्धौ भवतः। ब्रह्माण्डमहापुराणस्य तृतीयपादस्य नाम उपोद्घातपादः इति उच्यते। ब्रह्माण्डमहापुराणस्य चतुर्थपादस्य नाम उपसंहारपादः भवति। ब्रह्माण्डमहापुराणस्य उत्तरभागनाम्ना उपोद्घात उपसंहारपादौ 2 प्रसिद्धौ स्तः। ब्रह्माण्डमहापुराणे 61 इत्युक्ते 161 अध्यायाः सन्ति। ब्रह्माण्डस्य भौगोलिकस्थितिवर्णनाकारणात् एव ब्रह्माण्डमहापुराणस्य नाम ब्रह्माण्डमहापुराणं भवति। भारतादिदेशवर्णनं ब्रह्माण्डमहापुराणे एव कृतम्। ब्रह्माण्डमहापुराणस्य अनुषङ्गपादे वेदविस्तारः आलोचितः। वैवस्वतमनोः पत्न्याः नाम शतरूपा आसीत्। ययातेः पत्न्याः नाम शर्मिष्ठा अभूत्। सगरस्य 1,000 इत्युक्ते 1000 पुत्राः आसन्। भविष्यराजचरितं ब्रह्माण्डमहापुराणे उपोद्घातपादे आलोचितम्। 14 श्लोकानां मानलक्षणनिर्देशः ब्रह्माण्डमहापुराणे उपसंहारपादे विहितः। अन्वयव्यतिरेकाभ्यां ब्रह्मस्वरूपप्रतिपादनं ब्रह्माण्डमहापुराणे उपसंहारपादे कृतम्। अध्यात्मरामायणकथा ब्रह्माण्डमहापुराणाधारेण एव कृता इति विश्वकोशकारः अभिप्रैति। या रामायण कथा
ब्रह्मांड महापुराणाधारेण रचिता अस्ति। तत् रामायणस्य नाम अध्यात्म रामायणं भवति। ब्रह्मांड महापुराणे परशुराम कथायाः परं श्रीरामस्य कथा अस्ति। ब्रह्मांड महापुराणं गोदावरी नदीतीरमुत्तमं भवतीति वदति। गोदावरी नदी सह्याद्रि पर्वतस्य उत्तरस्यां दिशि वर्तते। परशुरामः तपश्चरणाय गोकर्ण तीर्थभूमिम् अचिनोत्। ब्रह्मांड महापुराणस्य निर्माणस्थानस्य नाम गोदावरी तटप्रदेशः इत्युक्ते आन्ध्रप्रदेशः भवति। ब्रह्मांड पुराणाधारेण कविः कालिदासः वैदर्भीगीतिं प्रधानरीतित्वेन अङ्ग्यकरोत्। ब्रह्मांड महापुराणस्य रचना विक्रमपूर्व षष्ठशताब्द्याम् एव आसीत्। अद्य वयं ब्रह्मांड महापुराणस्य विषये आलोचनां कृतवन्तः। श्वः गरुडपुराणस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।